कुमतिमतिभिः कुमतिमतिभिः इत्युक्ते कुत्सितमतिः नाम असत्यं प्रपञ्चं मिथ्या इति ये वदन्ति ताभिः कर्मकाण्डे निरस्ते कर्मकाण्डं तावत् निरसम् प्रामाण्ये ब्रह्मकाण्डैः सह गुणवचनैः क्रियते किं वदन्ति ब्रह्मवचनं ब्रह्म तावत् तैः उक्तम् एकमेव ब्रह्म अद्वितीयं ब्रह्म इत्यादि कर्मकाण्ड उपादेयं यदुक्तं तद् न वाच्यत्वानाश्रय ब्रह्म ब्रह्म तावत् एकमेव ब्रह्म एकमेव अद्वितीयम् इति उक्तम् वाच्यत्वानाश्रयत्वात् कथमुपनिषदां मानतां जानतां ते क्रियते तावत् कथं वाच्यार्थं कथयन्ति ब्रह्म सर्वदा एकरूपं वर्तते द्वित्वबहुत्वं नास्ति अतः प्रकृतिस्तावत् अविभक्त नाम रूपं वर्तते अतः उपनिषदां प्रामाण्यं कथं ज्ञातुं शक्यते एकमेव ब्रह्म इति वदति चेत् उपनिषदां प्रामाण्यं कथं भवितुमर्हति इति प्रश्नः अवगतो वा परं एतेभ्यः श्रुतिभ्यः न तुच्यन्ति श्रुतिमात्रं एतेन द्रोहं कुर्वन्ति अपि तु शारीरकायामपि शारीरकं नाम ब्रह्मसूत्ररूपं यत् शास्त्रं वेदान्तशास्त्रं तदपि ते तावत् द्रोहं कुर्वन्ति कथं पराशरभुवा शास्त्रं ब्रह्मज्ञानाय निर्मितम् असमञ्जसतां नीतम् अद्वैत ब्रह्मवादिभिः अत्र श्रीभाष्ये द्वितीयः श्लोकः भवति पाराशर्यवचस्सुधामुपनिषद्दुग्धाप्तिमन्द्यो कृतम् इति तद्वत् पराशरभुवः कः श्रीमद्व्यासः व्यासेन यत् शास्त्रं सूत्ररूपेण निर्मितं किमर्थं ब्रह्मज्ञानाय निर्मितम् तर्हि तदपि वेद जीवः ब्रह्म इति द्विविधम् यदुक्तम् अद्वैतं ब्रह्मवादिभिः नाम द्वैतमेव ब्रह्म जीवब्रह्मणोः द्वित्वरूपं यदुक्तं तन्न नाम जीवात्म परमात्मनोः ऐक्यरूपं ब्रह्म इति वदन्ति कुत्र वर्तते इत्युक्ते आत्मा वा इदमग्र आसीत् तत्त्वमसि श्वेतकेतो इत्यादि वेदेन अद्वैत ब्रह्मवादिभिः असमञ्जसतां नीतम् असमञ्जसतां नाम अयोग्यता नाम व्यासेन ब्रह्मज्ञानाय यत् शास्त्रं निर्मितं वेदान्तशास्त्रं तत् अद्वैत ब्रह्मवादिभिः असमञ्जसता रूपेण जाता श्लोकार्थः नाम இந்த காசரால எழுதப்பட்டதான இந்த சாஸ்திரம் பிரம்மஞானத்துக்கோசரம் பண்ணப்பட்டது ஆனா அது அத்வைதவாதிகளாலே அசமஞ்சசம் உபயோகம் இல்லாத மாதிரி கொண்டது இதானிம் யாதிருதः स्वभावः सर्वेश्वरः इदानीं भगवान् कीदृश स्वभावः केन रूपेण वर्तते इति चेत् तत् विपरीतमेव उशन्ति नाम इच्छां कुर्वन्ति विरुद्धमतयः क्रूरबुद्धयः किं सर्वज्ञमसर्वज्ञ इति सर्वपदा विधेयं तस्याप्यवाच इति सर्वमहागुणानां स्थानं न निर्गुण इतीह समस्तवेद वेद्यं त्ववेत्य इति जगदीशमाहुः स्वामिन् अद्वैतवादिनः कथं वर्तन्ते इत्युक्ते ते अद्वैतवादिनः वस्तुतः किं कुर्वन्ति सर्वं नाम भूत भविष्यत् वर्तमान रूप कालत्रयवर्तिनमपि जानाति सर्वज्ञः सर्वं जानाति इति सर्वज्ञः तं किं कथयन्ति अज्ञः अहमज्ञो मामन्यं च न जानामि इति श्रुतिवाक्यः अल्पज्ञः इति कथयन्ति नाम अद्वैतवादिनः सर्वज्ञं परमात्मानं अज्ञः
अल्पज्ञानवान् इति कथयन्ति। अत्र एवं सर्वेषां पदानां सर्वेषां शब्दानाम् अभिधेयं वाच्यं वदति सर्वमपि पदार्थजातं परमात्मनः वाचकमेव। सर्वेपि पदार्थाः परमात्मवाचकाः इति। एवं सर्वेषां गुणानां नाम सृष्टृत्वम् इत्यादि गुणानामपि स्थानं तावत् स एव इति उक्तं। तर्हि ते कथं कथयन्ति अद्वैतिनः इत्युक्ते निर्गुणं ब्रह्म सत्वरजस्तमादि गुणोरहितं ब्रह्म इति वदन्ति। एवं समस्तवेद्यं नाम समस्तैः वेदैः यः वेद्यं भवति सः अवेद्यः विज्ञातारमरे केन विजानीयात् इति सः ज्ञातुं न शक्यते। नाम अद्वैतिनां मते विषयत्रयम् उच्यते। सर्वज्ञः अल्पज्ञम् इति वदन्ति। एवं सर्वेषां गुणानां स्थानभूतः निर्गुणं ब्रह्म इत्युच्यते। एवं सर्वेषां पदानाम् अविधेयत्वं तत् वक्तुं न शक्यते इति वदन्ति। अवगतं वा? एतद् अद्वैतपक्षः। अवगतं वा? अतः एतदेव एवमेव किं बहुना विविध दुरितव्राजस्फीतद्विरव्यसनाकुलात् अतिमितन अमतस्तेजोवादात् वाभिदां परमेशिरुः अपगतपरिच्छेदमोदाम्बुधेरुपगच्छताम् मशकशिशुतो भेदो न स्यात् कुतो मदहस्तिनः। आश्चर्यमय अयं वर्तते। किमित्युक्ते विविध दुरितव्रातस्फीतस्थिरव्यसनाकुलात् विविधं नाम अनेकम् अनेकविध रूप दुरितं नाम पापं पापानां व्रातम् इत्युक्ते समूहः अनेकविध पापानां समूहेन स्फीतैः प्रवृत्तं तेन किं जातं स्थिरव्यसनाकुलात् स्थिरं नाम निश्चयरूपेण सर्वदा विद्यमान सुखेन पीडितात् अतिमितमतेः नाम अत्यल्प बुद्धिमान् कः जीवः अत्य अल्पित अल्पबुद्धेः जीवात् अभिधां परमेशुः नाम जीवादेव अनौचित्यं तैः सूचयति। न केवलं तत् द्वितीयं किमिति अपगत परिच्छेदामोदाम्बुधेः अपगतं नाम निर्गतं परिच्छेदः परिमितं तादृश आमोदक नाम आनन्दं सोत्रियस्य च कामगतस्य इति आनन्दस्य सागररूपम् अपरिमित आनन्दरूपः परमात्मा इति परिच्छेद आनन्दरूपदेहे परमेशुतुः नाम परमात्मा परमश्चासौ ईशश्च परमात्मा उपगच्छत नाम प्राप्नोति। कथं वर्तते इत्युक्ते मशकशिशुतः नाम मशकः इत्युक्ते कृमि तत् शिशोः मदयुक्तहस्तिनः अभेदः कुतो न स्यात्। मदयुक्तगदेन मदयुक्तगदः कथं मशकेन ताडयितुं शक्यते। अत्र एकम् उदाहरणं भगवद्गीतायां वर्तते। किम् इत्युक्ते विद्या विनय सम्पन्ने ब्राह्मणे कविहस्तिनि सुनितैव स्वभागे च पंडिताः समदर्शिनः इति कारणात् पंडितो वा भवतु स्वभावः वा भवतु स्वभावोका वा भवतु परन्तु शरीरमात्रभेदः वर्तते जीवगत साम्यं वर्तते। सः अभेद एव प्रतीयते जीवब्रह्मणोः अभेद एव प्रतीयते इति अस्य श्लोकस्य अर्थः। जीवब्रह्मणोः अभेदबोधक श्रुति प्रमाणम् अनेन श्लोकेन कविना निरूपितमस्ति। पुनः एकवारं पठामि। विविध दुरितव्रातस्फीतात् चिरव्यसनाकुलात् अमितमत्तेजो देवादबीजाम्बरमेषुः अपगतपरिच्छेदामोदाम्बुधेरुपगच्छताम् मशकशिशुतो अभेदो न स्यात् कुतो मदहस्तिनः। नाम मशकशिशोः अपि मदगतयुक्त गजस्य च अभेदः प्रतीयते। उभयोरपि
मेरुसरुषभयोरपि साम्यम् इति अन्येषु शास्त्रेषु प्रतिपादितम्। कुतः इत्युक्ते जीवब्रह्मणोः अभेदः इति वा कारणात् परस्परं जीवानामपि अभेद एव प्रतीयते इति तत्र वादः। अनन्तरम् अपरं दृश्यं मिथ्या दृष्टिगतापि मिथ्या दोषो मिथ्यैवेति याधीरभीटां साधिष्ठानां च विकिन्नेति चिन्ता साधिष्ठानां पंडितानां उदेति। पश्यन्तु अद्वैतनामतं किमस्ति? ब्रह्म सत्यं जगन्मिथ्या जीव ब्रह्मैव नापरः, ब्रह्म मात्रं सत्यं तद् व्यतिरिक्तं सर्वं मिथ्या इति तेषां मतः। तर्हि अत्र दृश्यं मिथ्या, दर्श्यमानपदार्थः मिथ्या वर्तते, दृष्टिगतापि मिथ्या, दोषः अपि मिथ्या। एवं तेषाम् एवं रूपेण अमीषां व्याधिः बुद्धिः वर्तते। स अधिष्ठानां चेति किं न इति। तर्हि अधिष्ठानेपि किं न स्यात्? साधिष्ठानां पंडितानाम् उदेति। ब्रह्म ब्रह्ममात्र सत्यं तद्व्यतिरिक्तं मिथ्या इति तेषां वादः कथं सङ्गच्छते? एकां तावत् मिथ्याज्ञानं भवति, ब्रह्ममात्र सत्यत्व ज्ञानं भवति, ते मिथ्यावादिनः मिथ्या न भवन्ति वा? ब्रह्म व्यतिरिक्तं जगत् सर्वं मिथ्या इत्युक्ते ब्रह्म व्यतिरिक्तस्य सर्वस्य मिथ्यात्वं ये कथयन्ति तेऽपि मिथ्यावन्तः खलु। तर्हि तेषां वाक्येन कथम् अस्माभिः प्रामाण्यं वक्तुं शक्यते इति श्लोकस्य तात्पर्यं। श्लोकार्थः अवगतो वा मैडम्? अवगतं स्वामी। मैडम वा जयश्री मैडम वल्ल्यां विश्वावसुः वदति पश्यतु अयस्य ऐवम् अहीसुरदूषणेषु विजृम्भिष्टाः। अहीसुरः इत्युक्ते तत्र ब्राह्मणाः, तेषां दूषणे एव भवान् उद्युक्तो मा भवतु। कुतः इत्युक्ते पारम्पर्यत आगतो निजकुले पन्तानः आतव्ययत्यद्वैतं परिगृह्यगन्धजगतो मिथ्यात्वमाचक्षत अत्येतुं निगमानशेषत इमान् कर्माणि निर्मातुमप्यास्ति चतुरानि काममितरे केतावदेतादृशाः। स्वामिन् पश्यन्तु, निजकुले अस्मिन्नेव वंशे अथवा अस्यामेव परम्परायां व्यास शङ्कराचार्यादि प्राचीन संप्रदाये ये पारंपर्यं वर्तते तस्मात् आगताः अद्वैत मार्गः न त्याज्यः। पारंपर्यात् आगतः निजकुले पन्था न त्यक्तव्यः। कुतः? अति प्राचीन परंपरागत संप्रदाय अत्यागतम् इति दोषः। प्राचीन पदस्य प्राचीन मार्गस्य त्यागः तावत् एकः दोषः। तर्हि अद्वैत संप्रदायः मात्वैः रामानुज संप्रदायवत् न आधुनिकः संप्रदायः। आधुनिक नाम किम्? अद्वैत संप्रदायः तावत् अति प्राचीनो भवति। तर्हि केवलं स्वकपोल कल्पित संकेत सिद्धि नाम अति प्राचीन सूत्रत्वानुसरणपूर्वं व्यास शंकराचार्य प्रभृतिः ईश्वरांशे प्रवर्तितम्। अतः अद्वैतवादे जीव ब्रह्मणोः ऐक्यं वदन्ति। अतः जगतः मिथ्यात्वम् असत्यत्वं ते कथयन्ति। परन्तु कथयन्तु नाम प्राचीनं यत् अद्वैत शास्त्रं वा प्राचीनः यः अद्वैत संप्रदायो वर्तते अतः ते तावत् मिथ्यात्वम् आचक्षतां मिथ्यात्वं कथयन्तु न। एते अद्वैतवादिनः मिथ्यात्वं कथयन्तु। अध्येतुर्निगमानशेष परन्तु श्रुति प्रामाण्यात् एकात्मं विना आत्मा एकैव विना अन्यत् सर्वं जगन्मिथ्या इति यद् वदन्ति तत् नाङ्गीकर्तुं शक्नुमः। अत्येतुं निगमानशेषधीमान् कर्माणि निर्मातुम् आस्तिक्यात् चतुराः। नाम आस्तिक्यात् अस्ति आस्तिकः इत्युक्ते अस्ति वेदविहितम् इति बुद्धिः एव येषां भवति ते आस्तिकाः। तेषां भावः तेषां यथेच्छं निर्माणम् आचरितुं कुशलाः
अद्वैतेभ्यो अन्याः अद्वैतसमाखे सन्ति यतः वैष्णवादयः न तावत् वेदस्य एकत्वं मन्त्रमपि यथार्थतया पठितुं शक्ताः नाम अद्वैतमते तावत् स्वबुद्धिकल्पितरीत्या किमपि परिकल्पनं कर्तुं प्रभवन्ति अतः तत् न स्वीकर्तव्यम् इति तात्पर्यम् एतावत्पर्यन्तमस्तु इतः परम् आगामि सप्ताहे प्रणम्योऽस्मि स्वामी। रामायणं